श्रीगुरुभ्यो नमः। ॐ नमो नारायणाय। नारायणीयम् अथ पञ्चषष्ठितमं दशकम्। गोपीजनाय कथितन्नियमावसाने मारोत्सवं त्वमथ साधयितुं प्रवृत्तः। सान्द्रेण चान्द्रमहसा शिशिरीकृताशे प्रापूरयो मुरलिकाय यमुनावनान्ते। सम्मूर्छनाभिरुदितस्वरमण्डलाभिः सम्मूर्छयन्तमखिलं भुवनान्तरालम्। त्वद्वेणुनादमुपकर्ण्य विभो तरुण्यः तत्तादृशं तमपि चित्तविमोहमापुः। तागेह कृत्य निरतास्तनयप्रसक्ताः कान्तोपसेवनपराश्च सरोरुहाक्ष्यः। सर्वं विसृज्य मुरलीरवमोहितास्ते कान्तारदेशमयि कान्ततनो समेताः। काश्चिन्निजाङ्गपरिभूषणमादधानाः वेणुप्रणादमुपकर्ण्य कृतार्थभूषाः। त्वामागताननु तथैव विभूषिताभ्यः तायेव सन्धुरुचिरे तव लोचनाय। धारन्नितं बभुवि काचन धारयन्ती काञ्चीं च कण्ठभुवि देवसमागता त्वां। हारित्वमात्मजघनस्य मुकुन्द तुभ्यं व्यक्तं बभाष इव मुग्धमुखी विशेषात्। काचित्पुचे पुनरसज्जितकञ्चुलीका व्यामोहतः परवभूभिरलक्ष्यमाणा। त्वामाययौ निरुपमप्रणयाति भासा राज्याभिषेकविधये कलशीधरेव। काश्चिद्गृहात् किल निरेतुमपारयन्त्यः त्वामेव देवहृदये सुदृढं विभाव्य। देहं विधूय परचित् सुखरूपमेकं त्वामाविशन् परमिमाननुदन्यधन्याः। जारात्मना न परमात्मतया स्मरन्त्यः नार्यो गताः परमहंसगतिं क्षणेन। त्वां प्रकाश परमात्मतनुं कथञ्चित् चित्ते वहन्नमृतमश्रममश्नुवीय। अभ्यागताभिरभितो व्रजसुन्दरीभिः मुग्धस्मितार्थवदनः करुणावलोकी। निस्सीमकान्तिजलधिस्त्वममीक्ष्यमाणेः विश्वैकहृद्य हर मे पवनीशरोगान्। इति श्रीमन्नारायणीये गोपीसमागमनवर्णनं नाम पञ्चषष्ठितमं दशकं समाप्तम्। नारायण कुलगुरो भगवन्नमस्ते। श्रीगुरुभ्यो नमः।